हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिसन्ता भिचाकाशीः जामिखुङ्गिरिसन्तहस्ते बिभर्ख्यस्तावे शिवाङ्गिरितरतां कुरुमाहिगुंसीः पुरुखं जगत शिवेनवचसात्वा गिरिसाक्षावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अधियावोचदधिवक्ता प्रथमो दैव्यो भिखाक अहिंश्च सर्वाञ्जं भयं सर्वाश्च जा तु धान्यो धराचिः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलाः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुंहेड इमहे असौजो वसर्पति नीलग्रीवो विलोहिताः उतैनं गोपा अदृश्यन्नदृश्यन्नुदाहारजाः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्त्वमुभयोरात्कन्योर्ज्याम जाश्च ते हस्त इखवाः पराता भगवो वप विजयन्धनुः कापर्दिनो विशाल्यो बाणवा उत अनेशन्नस्य जा इखव आभूरस्य निखङ्गधिः जाते हेतिर्मिढुष्टमहस्ते बभूवते धनुः तयास्मान्विश्वतस्त्वमायक्ष्माया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः
अथो ज इखुधिस्तवारे अस्मन्निधेहिताम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धिष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तवधन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधिः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखाः मानस्तोके तनये मान आयुखि मानो गोखुमानो अस्वे खुरीरिखाः मानो वीरान् रुद्रभामिनो वाधिर्रेहाविख्मन्ताः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सखपिञ्जरायत्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषायव्याधिने नानां पतये नमो नमो भवस्याहेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षानां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः
कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधीन आव्याधिनीनां पतये नमो नमो निखङ्गिने ककुभायस्ते नानां पतये नमो नमो नीचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिन इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसद्भ्यो मुष्णातां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो स्यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंघातिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः
क्षत्रिभियाः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभियो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभियाः स्वपातिभ्यश्च वो नमो नमो भावाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शीतिकण्ठाय च नमः कापर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशायाय च शिपिविष्टाय च नमो मेढुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरेखीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वसुवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुधन्याय च नमः शोभियाय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुखेनाय च शूरधाय च नमः शूराय च वभेदिने च नमो
विल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखाङ्गिने चेखुधिमाते च नमस्तीक्ष्णे खावे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो विद्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मायो भावाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्ज्याय च वार्ज्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सह्प्याय च फेन्याय च नमः सीकत्याय च प्रवाहज्याय च नमः किग्गुंशीलाय च क्षयणाय च नमः कापर्दिने च पुलस्ताये च नमः
ईरिण्याय च प्रपथियाय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्ज्याय च नमो हृदज्याय च निवेक्प्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पार्णाय च पार्णसदाय च नमः उद्गुरमाणाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः इक्षुकृद्भ्यो धनुःकृद्भ्यश्च वो नमो नमो वाह किरीकेभ्यो देवानागुंहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः अनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेखां पशूनां मा भेर्मारोङ्मोचनः किञ्चन ममात इमा रुद्राय तवसे कपर्दिनेक्षयद्वीराय प्रभरा महे मातिः यथा समासद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्नानातुराम् जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखाजी शिवारुतस्य भेखाजी तयानो मृडजीवासे परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेखस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुख्वमीढ्वस्तु कायतनयाय मृड मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचरपिना कं बिभ्रदागहि
विकीर्द्रव्यलोहितानामस्ते अस्तु भगवाः जास्ते सहस्रगुं हेतयोन्यमसमन् निवापन्तु ताः सहस्राणि सहस्रशो बाहवोस्तावहेतायाः तासामीशानो भगवः पराचीनामुखाकृधि असंख्याता सहस्राणि जयरुद्रा अधिभूम्यां ते खागुंसहस्रयो जाने वधन्वा नितन्मासि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि ते खागुंसहस्रयो जाने वधन्वा नितन्मासि नीलग्रीवाः शीतिकण्ठादिवग्गुं रुद्रा उपसृताः ते खागुंसहस्रयो जाने वधन्वा नितन्मासि नीलग्रीवाः शीतिकण्ठाः सर्वा अधाः क्षमाचराः ते खागुंसहस्रयो जाने वधन्वा नितन्मासि जे वृक्षे खुशकपिञ्जरा नीलग्रीवा विलोहिताः ते खागुंसहस्रयो जाने वधन्वा नितन्मासि जे भूतानामधिपतयो विशिखाशाः कापर्दिनाः ते खागुंसहस्रयो जाने वधन्वा नितन्मासि जे पधां पथिरक्षय ऐलवृदा आयुर्जुधाः ते खागुंसहस्रयो जाने वधन्वा नितन्मासि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणाः ते खागुंसहस्रयो जाने वधन्वा नितन्मासि जेन्ने खुव्वे विधियन्ति पातरे खुपिबतो जनान्न ते खागुंसहस्रयो जाने वधन्वा नितन्मासि ज एतावन्तश्च भूयागुंसश्च दिशो रुद्राव्येतस्थिरे ते खागुंसहस्रयो जाने वधन्वा
नेतान्मासि नमोऽस्तु रुद्रेभ्यो जे देवी जे खां वरेखमिखवाः तेभ्यो दशपराचिर्दशदक्षिणा दशप्रातीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुःखमो यश्च नो द्वेष्टितमे खाञ्जं भेदधमाः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे खां वात इखवाः तेभ्यो दशपराचिर्दशदक्षिणा दशप्रातीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुःखमो यश्च नो द्वेष्टितमे खाञ्जं भेदधमाः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवाः तेभ्यो दशपराचिर्दशदक्षिणा दशप्रातीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दुःखमो यश्च नो द्वेष्टितमे खाञ्जं भेदधमाः हरिः ॐ।